चतुर्दिक्षु प्रसिद्धासु प्रसिद्ध्यर्थं स्वनामतः चतुरोथा मठान् कृत्वा शिष्यान् संस्थापयद्विभुः चकार संयमाचार्यश्चतुरां नामभेदतः क्षेत्रं च देवतां चैव शक्तिं तीर्थं पृथक् पृथक् सम्प्रदायं तथाम्नायं भेदं च ब्रह्मचारिणाम् एवं प्रकल्पयामास लोकोपकरणाय वै दिग्भागे पश्चिमे क्षेत्रं द्वारका शारदा मठः कीटवालसम्प्रदाय स्थितश्रमपदे बुभे देवसिद्धेश्वरशक्तिर्भद्रकाळीति विश्रुता स्वरूपा ब्रह्मचार्याख्या आचार्य पद्मपादकः विख्यातं गोमतीतीर्थं सामवेदश्च तद्गतं जीवात्मा परमात्मैक्यबोधो यत्र भविष्यति विख्यातं तन्महावाक्यं वाक्यं तत्त्वमसीति च द्वितीया पूर्वदिग्भागे गोवर्धनमठस्मृतः भोगवालसम्प्रदायस्तत्रारण्यवने पदे तस्मिन् देवो जगन्नाथः पुरुषोत्तमसंहितः क्षेत्रं च वृषलादेवी सर्वलोकेषु विश्रुता प्रकाशा ब्रह्मचारीति हस्तामलकसंहितः आचार्यकथितस्तत्र नाम्ना लोकेषु विश्रुतः ख्यातं महोदधिस्थितं ऋग्वेदसमुदाहृतः महावाक्यं च तत्रोक्तं प्रज्ञानं ब्रह्म चोच्यते उत्तरस्यां श्रीमठस्य क्षेत्रं बदरिकाश्रमं देवो नारायणो नाम शक्तिपूर्णगिरीति च सम्प्रदायो नन्दवालास्तीर्थं चालकनन्दिका आनन्द ब्रह्मचारीति गिरिपर्वतसागराः नामानि तोटकाचार्यो वेदो दर्वणसंहितः महावाक्यं च तत्रायमात्मा ब्रह्मेति कीर्त्यते तुय्यो दक्षिणास्यां च शृङ्गेर्यां शारदामठः मलहानिकरं लिङ्गं विभाण्डकसुपूजितं यत्रास्ते ऋष्यशृङ्गस्य महर्षेराश्रमो महान् वराहो देवता तत्र रामक्षेत्रमुदाहृतं तीर्थं च तुङ्गभद्राख्यं शक्ति श्रीशारदेति च आचार्यस्तत्र चैतन्य ब्रह्मचारीति विश्रुतः वातिकादि ब्रह्मविद्या कर्ता यो मुनिपूजितः सुरेश्वराचार्य इति साक्षात् ब्रह्मावतारकः सरस्वतीपुरी चेति भारतारण्यतीर्थकौ गिर्याश्रममुखानि सुस्यर्वनामानि सर्वदा सम्प्रदायो भूरिवादो यजुर्वेद उदाहृतः अहं ब्रह्मास्मीति तत्र महावाक्यमुदीरितं चतुर्णां देवता शक्ति क्षेत्रानामान्यनुक्रमात् महावाक्यानि वेदांश्च सर्वमुक्तं व्यवस्थया इति श्रीमत्परमहंसपरिव्राजकभूपतेः आम्नायस्तोत्रपठनादिहा मुत्र च सद्गतिं प्राप्यन्ते मोक्षमाप्नोति देहान्तेनात्र संशयः इत्याम्नायस्तोत्रं सम्पूर्णम्।